श्री कुजार्चिताया श्री षडाननादित्यकुजार्चिताय श्रीनीलकण्ठाय दयामयाय श्रीवैद्यनाथाय नमः शिवाय गङ्गाप्रवाहेन्दुजटाधराय त्रिलोचनाय स्मर स्मरकालहन्त्रे समस्तदेवैरभिपूजिताय श्रीवैद्यनाथाय नमः शिवाय भक्तप्रियाय त्रिपुरान्तकाय पिनाकिने दुष्टहराय नित्यं प्रत्यक्षलीलाय मनुष्यलोके श्रीवैद्यनाथाय नमः शिवाय प्रभूतवातादिसमस्तरोगप्रणाशकर्त्रे मुनिवन्दिताय प्रभाकरेन्द्वाग्निविलोचनाय श्रीवैद्यनाथाय नमः शिवाय वाक्क्षोत्रनेत्राङ्घ्रिविहीनजन्तोः वाक्क्षोत्रनेत्राङ्घ्रिसुखप्रदाय कुष्ठादिसर्वोन्नतरोगहन्त्रे श्रीवैद्यनाथाय नमः शिवाय वेदान्तवेद्याय जगन्मयाय योगीश्वरध्येयपदाम्बुजाय त्रिमूर्तिरूपाय सहस्रनाम्ने श्रीवैद्यनाथाय नमः शिवाय स्वतीर्थमृद्भस्मभृताङ्गभाजाम् पिशाचदुःखार्तिभयापहाय आत्मस्वरूपाय शरीरभाजां श्रीवैद्यनाथाय नमः शिवाय श्रीनीलकण्ठाय वृषध्वजाय स्रकन्दभस्माद्यभिशोभिताय सुपुत्रधारादिसुभाग्यदाय श्रीवैद्यनाथाय नमः शिवाय बालाम्बिकेश वृद्वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणम् इति श्रीवैद्यनाथाष्टकस्तोत्रं सम्पूर्णम्